श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं सप्तोत्तरशततमः सर्गः। ततः प्रवृत्तं सुक्ररं रामरावणयोस्तदा सुमहद् वैरतं युद्धं सर्वलोकभयावहम्। ततो राक्षससैन्यं च हरीणां च महद्बलं गगृहीत प्रहरणं निश्चेष्टं समवर्तत। संप्रयुद्धौ तु तौ दृष्ट्वा बलवन्नरराक्षसौ व्याक्षिप्तहृदया सर्वे परं विस्मयमागताः। नानाप्रहरणैर् व्यग्रैर् भुजैर्विस्मितबुद्धया तस्तु प्रेक्ष्य च सर्वं ते नाभिजग्मुः परस्परं रक्षसां रावणं चापि वानराणां च राघवं। पश्यतां विस्मिताक्षाणां सैन्यं चित्रमिवाबभौ। पश्यतां विस्मिताक्षाणां सैन्यं चित्रमिवाबभौ। तौ तु तत्र निमित्तानि दृष्ट्वा राघव रावणौ कृतबुद्धि स्थिरामर्षौ युयुधाते ह्यभीतवत् जेतव्यमिति काकुत्स्थो मर्तव्यमिति रावण। धृतो स्ववीर्य सर्वस्वं युद्धे दर्शयतां तदा ततः क्रोधात् दशग्रीवः शरान् सन्धाय वीर्यवान् उमोच ध्वजमुत्तिश्य राघवस्य रथे स्थितं तेषा शरास्तमनासाद्य पुरन्दररथध्वजं रथशक्तिं परामृश्य निपेतुर्धरणीतले। ततो रामोऽपि संक्रुद्धश् चापमाकृत्य वीर्यवान् कृतप्रतिकृतं कर्तुं मनसा सम्प्रचक्रमे रावणध्वजमुद्दिश्य उमोच निशितं शरं महासर्पमिवासख्यं ज्वलन्तं स्वेन तेजसा रामशिक्षेप तेजस्वी केतुमुद्दिश्य सायकं जगामसमहीं बित्वा दशग्रीवध्वजं शरः सनिकृतो अपतत् भूमौ रावणस्योन्मतनं दृष्ट्वा रावणः स महाबल सम्प्रदीप्तोऽभवत् क्रोधात् अमर्षात् प्रदहन्निव सरोषवशमापन्नः शरवर्षं ववर्षः। रामस्य तुरगान् दीप्तैः शरैर्विव्याध रावणः ते दिव्यो हरयस्तत्र नास्खलन्नापि बभ्रमुः स्वस्थहृदयाः पद्मनालैरिवाहताः। तेषामसम्भ्रमं दृष्ट्वा वाजिनां रावणस्तदा भूय एव ससंक्रुद्धः शरवर्षं मुमोचः गदाशपरिघांश्चैव चक्राणि मुसलानि च गिरिशृङ्गानि वृक्षांश तथा शूलपरश्वधान् मायाविहितमेतत्तु शस्त्रवर्षमपातयत् सहस्रशस्तदा बाणान् भ्रान्तहृदयो हृदयोद्यमः तुमुलं त्रासजननं भीमं भीमप्रतिस्वनं त्वद्दर्शमभवद्युद्धे नैकशस्त्रमयं महद् विमुच्य राघवरतं समन्ताद्वानरे बले सायकैरन्तरिक्षं च चकारसुनिरन्तरम् मुमोच च दशग्रीवो निस्सङ्गेनान्तरात्मना व्यायच्छमानं तं दृष्ट्वा तत्परं रावणं रणे प्रहसन्निव काकुत्स्थः सन्दधे निशिताक्षरान् समुमोच ततो बाणान् शतशोतसहस्रशः। तान् दृष्ट्वा रावणचक्रे स्वशरैः किं निरन्तरं ताभ्यां नियुक्तेन तदा शरवर्षे
रुद्रेण भास्वता शरबद्धमिवा भाति द्वितीयं भास्वतं वरं नानिमित्तो भवद्भानो नानिर्भेता न निष्फल अन्योन्यमभिघम् अभिसंहत्य निपेतु धरणीतले तथा विसृजतो बाणान् राम रावणयोर्मृधे प्रायुद्ध येताम् अविच्छन् नमस्यन्तौ सव्यदक्षिणम् चक्रतुश्च शरैर्घोरैर्निरुच्छ्वासमिवाम्बरम् रावणस्य हयान् रामो हयान् रामस्य रावण जघ्नुस्तौ तदान्योन्यम् कृतानुकृतकारिणौ एवं तु तौ सुसंकृद्धौ चक्रतुर्युद्धयुमुत्तमं मुहूर्तमममवद्बद्धं तुमुलं रोमहर्षणम् प्रयुध्यमानौ समरे महाबलौ शितैशरैरावणलक्ष्मणाग्रजौ ध्वजावपातेन स राक्षसाधितो साधिपो भृशं प्रचुक्रोध तदा रघुत्तमे तौ तथा युध्यमानौ तु समरे राम रावणौ ददृशु सर्वभूतानि विस्मितेनान्तरात्मनाम् अर्धयन्तौ तु समरे तयोस्तौ स्यन्दनोत्तमौ परस्परमभिक्रुद्धौ परस्परमभि धृतौ परस्परवदे युद्धौ घोररूपौ बभूवतु मण्डलानि च वीतिश्च गतप्रत्यागतानि च दर्शयन्तौ बहुविधां सूतौ सारथ्यजां गतिम् अर्दयन् रावणं रामो राघवं चापि रावणः गतिवेगं समापन्नौ प्रतिवेग वेगनिवर्तने क्षिपतो शरजालानि तयोस्तौ स्यन्दनोत्तमौ चेरतु संयुगमहीं सासारो जलदाविव दर्शयित्वा तदा तौ तु गतिं बहुविधां रणे परस्परस्याभिमुखौ पुनरेव च तस्ततु दूरं दूरेण रथयोर् वक्त्रेण वाजिनां पताकाश्च पताकाभिः समीयुस्थितयोस्तदा रावणस्य ततो रामो धनुर्मुक्तैशितैशरैः चतुर्भिश्चतुरो दीप्तान् हयान् प्रत्यय सर्पयन् सक्रोधवशमापन्नो हयानामपसर्पणे मुमोच निशितान् बाणान् राघवाय दशानन सोऽतिविद्धो बलवता दशग्रीवेण राघवः जगामन्विकारं च न चापि व्यतितो भवत् चिक्षेप च पुनर्बाणान् वज्रसारसमस्वतान् सारथिं वज्रहस्तस्य समादिश्य दशाननः मातलेस्तु महावेगाः शरीरे पतिता शराः न सूक्ष्ममपि सम्मोहं व्यतां वा प्रदुर्युधि तया दर्शनया क्रुद्धो मातलेर्न रत्ततात्मनः चकार शरजालेन राघवो विमुखं नृपुं विंशतिं त्रिंशतिं षष्टिं शतशोतसहस्रशः उमोच राघवो वीरः सायकान् स्यन्दने रिपोः रावणोऽपि ततः क्रुद्धो रतस्थो राक्षसेश्वरः गदामुसलवर्षेण रामं प्रत्यर्दय अर्दने प्रयुक्तं पुनर्युद्धं तुमुलं रोमहर्षणं गदानां सुसलानां च परिघानां च निस्वनैः शराणां पुङ्गवातैश्च क्षुभिता सप्त सागराः क्षुब्धानां सागराणां च पातालतल वासिनः व्यतिता दानवाः सर्वे पन्नगाश सहस्रशः चकम्पे मेदिनी
कृत्स्ना सशैलवनकाननां भास्करो निष्प्रभश्चासीन्नवौ चापि मारुतः ततो देवा स गन्धर्वा सिद्धाश्च परमर्षयः चिन्तामापेदिरे सर्वे सङ्किन्नरमहोरगाः स्वस्ति गो ब्राह्मणेभ्यस्तु लोकास्तिष्ठन्तु शाश्वताः जयतां राघवः सङ्ख्ये रावणं राक्षसेश्वरम् एवं जपन्तो पश्यन्स्ते देवासर्षिगणास्तदा राम रावणयोर्युद्धं सुघोरं रोमहर्षणं गन्धर्वाप्सरसां लङ्का लङ्का दृष्ट्वा युद्धमनुपमं सागरं चाम्बर प्रख्यम् अम्बरं साररूपमं सागरोपमं राम रावणयोर्युद्धं राम रावणयोरिव एवं ब्रुवन्तो ददृशुस् तद्युत्तं राम रावणं ततः क्रोधान् महाबाहु रघूणां कीर्तिवर्धनः सन्धाय धनुषा रामः शरमाशि विशोपमं रावणस्य शिरोच्छित्तं क्षीमञ्च वलितकुण्डलं तच्छिरपतितं भूमौ दृष्टं लोकैस्त्रिभिस्तदा तस्यैव सदृशं चान्यत् रावणस्योस्थितं शिरः तक्षिप्तं क्षिप्तहस्तेन रामेण क्षिप्रकारिणा द्वितीयं रावणशिरश्छिन्नं संयति सायकैः छिन्नमात्रं च तच्छीशं पुनरेव प्रदृश्यते तदप्यश्य निसङ्काशैः छिन्नं रामस्य सायकैः एवमेव शतं छिन्नं शिरसां तुल्यवर्चसां न चैव रावणस्यान्तो दृश्यते जीवितक्षये ततः सर्वास्त्र विद्वीरः कौसल्यानन्दवर्धनः मार्गणैर्बहुभिर्युक्तश् चिन्तयामास राघवः मारीचो नियतो यैस्तु करो यैस्तु यद्दूषणः क्रौञ्चावटे विराधस्तु कबन्धो दण्डतावने यैः साला गिरयो भग्ना वाली च क्षुभितोन्बुद्बुधि तैमे सायकाः सर्वे युद्धे प्रात्ययिका मम किं तु तत्कारणं येन रावणे मन्दतेजसः इति चिन्तय परश्वासयत् अप्रमत्तश्च संयुगे ववर्ष शरवर्षाणि राघवो रावणो रसि रावणोऽपि ततः क्रुद्धो रतस्थो राक्षसेश्वरः गदामुसल वर्षेण रामं प्रत्यर्धय अर्धने यद्रणे प्रत्यर्धयर्द्रणे तत्प्रवृत्तं यद् महद्युद्धं तुमुलं रोमहर्षणम् अन्तरिक्षे च भूमौ च पुनश्च गिरिमूर्धनि देवदानवयक्षाणां पिशाचोरगणगराक्षसां पश्यतां तन्महद्युद्धं सर्वरात्रमवर्तत नैव रात्रिं न दिवसं न मुहूर्तं न च क्षणं राम रावणयोर्युद्धं विराममुपगच्छति दशरथसुतराक्षसेन्द्रयोस्तयो जयमनवेक्षरणे च स राघवस्य सुरवररथसारथिर्महात्मा रणरथराममुवाच वाक्यमाशु इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्तोत्तरशततमः सर्गः।